अग्रे। नंदा मंदाराध्ये कल्पक वृक्ष विशेषैर्विशिष्टतर फलदैः शिशिरित चतुराशे अंतर्बाला तप चंद्रिका कुले च तले। ऐक्षव जल निधि हरि कण जाल कवाहिना च गंध वहेन संते वितेज सुरतरु सुमना कृत मधुपक्त चलन परेण। ये शिवम मणि जी अद्य आचार्य प्रणवादि बीज पीठस्थितेन दीर्घान्वितेन सता अंगानि षड्विध ध्यायन् षड्विध ध्यान मंत्री विघ्नेश्वरस्य बीजेन। तत्र प्रणवादि बीजः मध्ये ओंकारः परितः श्रींकारः रमाबीजं तदनन्तरं ह्रीं हृल्लिका क्लीं मादनबीजं ग्लौं वराहबीजं धरणीबीजं और गंग इति गणेशबीजं। तो येषां श्रीबीजं भवति लक्ष्मीनारायणाभ्यां, ह्रीं बीजं भवति उमामहेश्वराभ्याम् और ग्लौं बीजं भवति धरणीवराहाभ्यां। तदनन्तरं क्लीं बीजं भवति रतिरतिपतिभ्यां, ग्लौं धरणी वराहाभ्यां और मध्ये भवति गणेशः। तो प्रणवादि बीज पीठस्थितेन स्वरान्वितेन सता अंगानि अंगन्यासः कथं क्रियते गां गीं गौं गैं गौं गः। प्रणवपुटितैः पञ्चबीजैः अत्र पञ्चबीजानि कानि खलु प्रणवः और पंचबीजै श्रीं ह्रीं क्लीं ग्लौं गं श्रीं ह्रीं क्लीं ग्लौं गं इति पञ्चबीजाक्षरैः गणपति अत्र श्रीविद्या क्रमानुसारी गणपतिः वर्तते। तो तस्य भगवतः गणपतेः न्यासविशेष मंत्रात्मकत्वम् अपि सूचितं। प्रणवपुटितैः पञ्चबीजैरङ्गुलीषु विन्यस्य अवशिष्टेन करयोः व्याप्य अन्या अंगानि अंगुलीषु विन्यस्य मूले देहे त्रिशो व्याप्य प्रणवपुटितां बीजपञ्चकं मूर्धादिषु विन्यस्य अवशिष्टेन तथैव तत्रैव व्याप्य तथैव पंचवक्त्रेषु दोः पदसन्ध्य दोः हस्तयोः पदपादयोः सन्ध्यग्रेषु कटिद्वयांस द्वयचतुष्टय प्रादक्षिण्येन न्यसित्वा पदाष्टकमष्टाधारेषु न्यसेत पदचतुर्दशकं चेत चतुर्दशाधारेषु। तो अत्र न्यासः आदौ एकस्तु स्पष्टं प्रणवपुटितैः ओं श्रीं ओं ह्रीं ओं क्लीं ओं ग्लौं ओं गः। तो द्वितीयः भवति प्रणवपुटितं बीजपञ्चकं मूर्धादिषु। तत्र ओं ग्लौं ओं मूर्धनि तदनन्तरं श्रीं ग्लौं श्रीं ओं श्रीं मुखे और एवमेव पंचवक्त्रेषु अर्थात मूर्धनि स्थाने प्रथमः वक्त्रं भवति, द्वितीयं मुखे भवति, तृतीयं दक्षकर्णे, चतुर्थः वामकर्णे, पंचमं भवति चोरकूपे अर्थात कंठकूपे। तो एवं एतेषु पंच प्रणवं प्रणवपुटितं बीजपञ्चकं मूर्धादिषु विन्यस्य अवशिष्टेन तत्रैव व्याप्त तदैव पंचवक्त्रेषु दोः हस्ताभ्यां पदपादयोः संध्यग्रेषु और कटिद्वय अंशद्वय और प्रादक्षिण्येन न्यसित्वा प्रादक्षिण्येन तत्र पादम् आरभ्य पादाष्टकम् अष्टाधारेषु न्यसेत। पदाष्टकम् अष्टाधारेषु एवं अष्टाधाराः आधाराः भवन्ति। आधारः भवति पादद्वयं हस्तद्वयं संध्यग्रं कटिः अंशद्वयं और अंशद्वयं हृदयं हृदयं तत्र एवम् आहत्य अष्टाधाराः। मूलाधार वृषणलिंग मूल जठर नाभिधर हृदयो तो चतुर्दशाधार पक्षे
अष्टाधार पक्षे ओम तत्सत्परब्रह्मणे नमः। अष्टाधार पक्षे भवति उक्त स्थानेषु चतुर्दशाधार पक्षे दशकं चेत् दशाधारेषु मूलाधार वृषणे लिंगमूले जठरे ओम जठरे नाभि उदर हृदय उरु उरः गलनंबिका गलनंबिकायां भ्रूमध्ये ललाट केशान्तः मूर्धानः चतुर्दशाधाराः भवन्ति और दशाधार पक्षे वृषण जठर उदर और वृषण जठरो उदर उदरोः उरुवर्ज्यः तत्र उरुद्वयं हृदयोरो इति लिखितम् उरः उरुः यत्र न भवति तेन चतुर्दश इति स्थाने दशाधारः केशान्तवर्ज्या नवाधारः केशान्ताः मूर्धानः केशान्ताः द्वादशान्त केशाञ्चित् मते भवति तत्र नवाधारः एवं न्यासे अष्टाधारः चतुर्दशाधारः दशाधारः नवाधारः इति न्यासप्रकाराः अर्थात् भेदाः सन्ति केशान्तवर्ज्या नवाधारा ललाटवर्ज्या अष्टाधारा बीजषट्कं पदषट्कं बीजषट्केन तत्र प्रणवम् आहत्य बीजषट्कं भवति यद्वा गां गीं गूं गैं गौं गः इति गकारस्य एव तत्र स्वरादि प्रयोग ह्रस्वदीर्घ इत्यादि प्रयोजनेन पदषट्कं भवति। तो एतावता केवलं पञ्चबीजाक्षराणाम् अत्र उल्लेखः न्यासस्थानम् पञ्चबीजाक्षराणां न्यासस्थानानि सन्ति। वरद इत्यन्तं सप्तमवशिष्टम् अष्टम इति अष्टपदपक्षः। तो अष्टपदे वरद वरवरद वरद नवपदे गणपते वरवरद नवपदपक्षे गणपते। तो अत्र न्यासः इति अष्टाधारन्यासे ललाटवर्ज्यः बीजषट्कं पदषट्कं वरद इत्यन्तं सप्तमाम् अवशिष्टम् अष्टदलम् इति अष्टपदपक्षः। तत्र ग्लौं गं गणपतये वरवरद नवपदे गणपतये दशमे सप्तमे वरवरद इति अष्टमं वरवरदान्त ये केवलं वरदान्त गणपते वरद दशमे पदे सर्वजनं मे नवमम् अवशिष्टं दशमं चतुर्दशपदे वरवरद इति पदद्वयम् अवगन्तव्यम्। तो अत्र एकाक्षर अष्टाक्षर पक्षः नवाक्षर पक्षः अष्टाधार पक्षः दशाधार पक्षः चतुर्दशाधार पक्षः दशाधार पक्षः नवाधार पक्षः एवं भवन्ति। अष्टाधार पक्षः तत्र भवन्ति न्यासभेदाः बीजषट्केन पदषट्केन वरद इत्यन्तेन वरद इति द्विवारम् उच्चारिते सति एवम् आहत्य भवन्ति न्यासाः वर्णन्यासाः। तो तत् पदद्वयम् अवगन्तव्यम्। भ्रूमध्य मूर्ध भ्रूमध्य अक्षिद्वय स्थ करवीजं कर कर करपत् करपत् संधि संध्यग्र गल हृत हृत्सु वर्णन्यासः पदन्यासात् पूर्वमेव। मूर्धा मूर्ध भ्रूमध्यात् चिद्वास्येषु चिद्वयास्येषु अक्षि द्वय आस्येषु बीजपंचकम् अर्थात मूर्धनि श्रीं और ह्रीं भ्रूमध्ये क्लीं अक्षिद्वयोः अक्षिणी द्वयोः श्रीं ह्रीं क्लीं और आस्ये गलौं तत्र मूर्ध भ्रूमध्ये श्रीं ह्रीं क्लीं ग्लौम इति और गम सर्वजनम मे वशमाने स्वाहा इत्यनेन सहितं न्यासं कुर्यात्। तथा करपत करसन्ध्यग्रेषु अपि करसन्धिः तस्य अग्रे करसन्धिः और कर जानुद्वय गुल्फद्वय नाभिषु अपि स्तनद्वय पृष्ठ कंठपृष्ठ ककुत्सु अपि ककुत् भवति
कंठ ये ओ गलं गलपृष्ठभागः एवं विभूतिन्यासः द्विप्रकारः विभूतिन्यासः अग्रे भवति पुनः बीजपञ्चकम् एव मूर्धन मूर्धा भ्रूमध्य अक्षिवदनेषु सर्वजनम् इत्यादि व्यापकत्वेन न्यसेत तत्र एकैकं पदं पञ्चबीजाक्षराणि तदनन्तरं गणपतये गणपतिपदं तदनन्तरं वरवरदपदं तदनन्तरं वरदपदं वरपदं तदनन्तरं वरदपदं वरवरद तदनन्तरं सर्वजनं मे इत्यादि पदं भवति तो एवं मूर्धादिपञ्चभूतस्थानेषु नाभि तत्पार्श्व्य कंठ तत्पार्श्वेषु विघ्नषटकं सशक्तिकं निधिद्वयं च स्तनद्वयाधः पुनः ब्राह्मण्यादिकं ब्राह्मण्यादिक मालिकादिवृत्तेषु उक्तेषु स्थानेषु च अर्थात तदनन्तरं विघ्नादित्र विघ्नषटकं सशक्तिकं विघ्नषटकं भवति रिद्ध्यामोद समृद्धि प्रमोद कांति सुमुख मदनावती द्रौम तद्रवा विघ्न द्राविणी विनिकर्त्री वसुधारा शंगनिधि वसुमती पद्मनिधि तो एत यद्वा विघ्नषटकम् अत्र स्पष्टं नास्ति सशक्तिकं निधिद्वयं च तत्र निधिः वसुधारा शंगनिधि वसुमती पद्मनिधि तो एवं आहत्य षट् शक्तयः भवन्ति स्तनद्वयाधः एतासां वा न्यासं कुर्यात् तदनन्तरं सामान्य पटलोक्तन्यासाश्च कार्या तदनन्त एतावता विशेषन्यासाः सन्ति पंच बीजाक्षरेभ्यः और वरवरद इति अवशिष्ट मंत्रस्य अवशिष्ट पदेभ्यः और तदनन्तरं सामान्य पटलोक्तन्यासाः कार्याः अस्य गम बीजं ह्रीं शक्ति क्लीं कीलकम् इति स्वयमेव ऊहनीयम् तदनन्तरं भगवतः गणेशस्य ध्यानं कीदृशं वर्तते इति अग्रे वक्ष्यते विघ्नेश्वरस्य बीजेन मन्दाराद्यै कल्पकवृक्षविशेषैर्विशिष्टतरफलदैः शिशिरितचतुराशी अन्तर्बाला तव चन्द्रिका कुले च तले ये श्रीचक्रार्चनं कुर्वन्ति रामसलायी जी सम्प्राप्ता न सन्ति वा मम ध्वनि तत्र प्राप्नोति किम् प्रणम्यन्ते स्वामीचरण हाँ जी नारायण भक्तां ध्वनि सम्यक् आयाति अच्छा रामसलायी जी सन्ति रामसलायी महोदया सन्ति अच्छा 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 लॉगिन कृत्वा क्वचित् प्रस्थिता वा अच्छा ये एभ्यः श्रीचक्रार्चने तत्र वापिकाः भवन्ति मणिमय मंडपानाम अभ्यंतरे अमृतवापिका विमर्शवापिका बाला और आनंदवापिका अमृतवापिकायां भगवान गणेशः भवति विमर्शवापिकायां दंडनायिका वाराही भवति और आनंदवापिकायां भवति तारांबिका तो गणेशः तत्र ऐक्षव जलनिधि लहरी अत्र तु आनंदवापिका श्रीविद्यांगत्वेन स्वतंत्रोपास्तौ इक्षुसारस्य समुद्रम इक्षुसार समुद्रस्य अभ्यन्तरे लहरी कणजालकवाहिना च गन्धवहेन संसेविते च सुरतरु सुमनः मधुपपक्ष चलन परेण मंदारादि कल्पवृक्षाणां तो मंदार वाटिका पारिजात वाटिका कल्पक वाटिका चंदन हरिचंदन वाटिका कदम्ब वाटिका संतान वाटिका इति वाटिका षड् वाटिकानां मध्ये तद्भवति कल्पवृक्षः नीपवृक्षाणां तत्र वाटिका भवति तस्मिन् भवति चंद्रिकाकुलः बालातपोद्गारः चंद्रिकोद्गारः महाशृंगारपरिखा महाचंद्रिकोद्गार बालातपोद्गारे भवति ऐक्षवजलनिधिः तस्यैव अमृतवापिका इति नाम ऐक्षववापिका इति नाम ऐक्षवजलनिधिलहरी इक्षुसारस्य समुद्रं वर्तते तस्य समुद्रस्य जलनिधिः तस्मिन् समुद्रं तस्य लहरीभिः कणजालकवाहिना गन्धवहेन संसेविते तत्र मलयं त्रिविधं
किं केवल शीतलमन्द सुगन्ध इति वायुः तत्र प्रवहति इक्षुसागरे इक्षुसार सागरे तत्र सुरतरुमनसः श्रित मधुप मधुपक्ष चलनपरेण मधुप मधुपपक्षचलनपरेण सुरतरु कल्पवाटिकायाः वृक्षोपरि मधुपानां तत्र चालनेन तत्सर्वं गुञ्जायमानं वर्तते रत्नमये मणिवज्रप्रवाल तदनन्तरं रत्नमयं मणिवज्रप्रवाल फलपुष्पपल्लवस्य तत्र यद् गणेशलोके पुष्पपल्लवस्य सतः महतो अधस्तात् तस्य अधस्तात् ऋतुभिर्युगपत् संसेवितस्य तो सर्वेपि ऋतवः षड् ऋतवः तत्र उपतिष्ठन्ते ये श्रीविद्याङ्गत्वेन रामसलाई महाभागः सम्प्राप्तः संपदा प्रणमन्ते संपदा ओम नमो नारायण तो ये वापिकानां मध्ये रत्नदीपः वर्तते रत्नदीपस्य मध्ये तत्र मुक्तारत्नमयप्राकाराय नमः मुक्तारत्नप्राकारस्य अभ्यन्तरे ही अमृतवापिका विमर्शवापिका और आनन्दवापिका वापिकाः सन्ति वापिकात्रयः तेषु आनन्दवापिकायां भवति ताराम्बा विमर्शवापिकायां भवति दण्डनायिका वाराही माता वाराही अम्बा और अमृतवापिकायां भवति भगवान् गणेशः तो तत्र शिशिरित ऐक्षवजलनिधिलहरी कणजालोकवाहिना च गन्धवयेन संसेविते सुतरुमनः सुमनसः श्रितमधुप पक्षचालनपचलनपरेण रत्नमये मणिवज्रप्रवाल फलपुष्पपल्लवस्य स्वतः महतोधस्ताद् ऋतुभिर्युगपत् संसेवितः स कल्पतरोः कल्पतरुवाटिका अत्र भवति एक कल्पतरोः अधस्तात् षड् ऋतूनां निवासः भवति षड् ऋतूनां युगपत् एव तत्र निवासः भवति मुखपाद पीठग लिपिमय पद में तो एक सिंहस्य अकारादिवर्णानां तत्र सिंहमुख पादयोः पीठे तत्र लिपिमय पद्मं वर्तते लिपिमय अकारादि क्षकारान्त लिपीनां यद्वा अष्टवर्ग उत्थपदमे त्रिषट्कोणोल्लसिते षट्कोणोल्लसिते तस्य अभ्यन्तरे त्रिकोणोल्लसिते षट्कोणोल्लसिते आसीनस्त्वेकरदो एकरदः भवति एकदन्तः अनेकदन्तम् एकदन्तम् उपासमहे यो शिवमणि जी भगवतः गणेशस्य अपरः दन्तं केन भग्नं दन्तः केन भग्नं मणिजी सन्ति जी स्वामीचरणाः प्रणम्यन्ते स्वामीचरणाः ये कस्मिन् तत्र पुराणेषु अस्य उल्लेखः वर्तते भवान् पुराण इतिहासम् अधीते अतएव ये भगवतः गणेशस्य एकं रदनं भग्नं तत् केषाञ्चित् मते महोदरेण भग्नं केषाञ्चित् मते गणेशेन भग्नं केषाञ्चित् मते परशुरामेण भग्नं जी स्वामीचरणाः भवतां मते केन खण्डितः जी स्वामीचरणाः तत्र परशुराम यः भवता उक्तं तदेव मयापि पठितं स्वामीचरणाः जी स्वामीचरणाः भगवतः परशुरामेण खण्डितं तेन भगवान् गणेशः प्रहृष्टः प्रसन्नः सन् तस्मै स्वपरशुं दत्तवान् जी स्वामीचरणाः त्रिकोणस्थ आसीनस्वीकरदो बृहदुदरो दशभुजो अरुणो गजवदनः बृहदुदरः प्रचण्डतुन्दिलः ये अत्र लौकिकाः ये बहु घस्मराः भवन्ति बहु खादन्ति ते तु वराकाः तुन्दिला एव केवलं गणेशः भवति प्रचण्डतुन्दिलः
भजे प्रचंड तुंदिलम सदंत शूकभूषण बृहदुदरः दशभुजो अरुणो गजवदनः। तो दश भुजा दशभिः बाहुभिः किं धारयति? एकेन बीजापूरम अपरेण गदा तृतीयेण इक्षुः इक्षुकार्मुक चतुर्थेन रुजा अर्थात ये पाशः अंकुशः एकेन पंचमेन चक्रम षष्ठेन अब्जः सप्तमेन पाशः अष्टमेन उत्पलम नवमेन व्रीहि नहीं अष्टमेन व्रीह्यग्रम यतो हि ये इक्षुकार्मुक इति एक एव पदम् आसीत्। अग्रम स्वविषाण दश नवमेन हस्तेन और दशम हस्तेन रत्नकलशम। तो एवं दशभुजः अरुणः अरुणवर्णः ध्येयो वल्लभया च पद्मकरया श्लिष्टो ज्वलदभूषया विश्वोत्पत्ति विनाश संस्थिति करो विघ्नो विशिष्टार्धतः। अत्र पाठभेदः वर्तते। अस्माकं पाठः ध्येयो वल्लभया सपद्मकरया, अत्र चकारः वर्तते। ध्येयो वल्लभया सपद्मकरया श्लिष्टोज्ज्वलदभूषया विश्वोत्पत्ति विपत्ति संस्थिति करो विघ्नेश इष्टार्थतः। अत्र पाठः कस्मिन् अस्मिन् प्रपञ्चसारे ध्येयो वल्लभया च पद्मकरया श्लिष्टोज्ज्वलदभूषया विश्वोत्पत्ति विनाश संस्थिति करो विघ्नो विशिष्टार्थतः इति पाठः स्वीक्रियते। करपुष्कर धृतकलशश्रुतमणि मणिमुक्ताग्रवालवर्षेण अविरतधारां विकिरन् परितः साधक समग्र संपत्त्यै। अपरः ध्यानः द्विभुज ध्यानेन करपुष्कर कलशश्रुत हस्ते पुष्करः पर्णः यद्वा कमलेन और कलशेन मणिमुक्ता प्रवालादि अविरतधारां वर्षते। विकिरन् परितः साधक समग्र संपत्त्यै मदजल लोलुप मधुकर मालां निजकरण ताल ताडनया। यदि मधुपाः ये गण्डस्थलेषु मदस्रावः भवति भगवतः गणपस्य तत्तेन लोलुपाः भृङ्गानाम् अलयः तत्र सम्प्राप्नुवन्ति पङ्क्तयः तान् निस्सारयितुं करणेन ये शूर्पकर्णः तर्हि एव भवति। भगवान् गणेशः तान् निस्सारयितुम् अविरतधारां विकरन्। तो ईदृशः मदजललोलुपमधुकरमालां निजकर्णतालताडनया निर्वासयन् तान् निस्सारयितुं करणतालं सदैव चालयति करणद्वयं। मुहुरमरैः सुरैश्च सेवितो युगपत् सुरैः असुरैः अपि सेवितः भगवान् गणेशः अस्मान् पातु। यद्वा विशिष्टार्थता इति पुरा प्रोक्तं तस्यैव यः अपि अन्वयः। तो गणेशस्य सुराः सुरेभ्यः अपि गणेशः सेव्यते असुरैरपि सेव्यते। अग्रेत बिल्बम् अभितश्च रमा रमेशौ तद्दक्षिणे भटजुषौ गिरिजा वृषाङ्गौ। भट्ट जी पठ्यते। पृष्ठेदपिप्पलजुषौ रतिपुष्पबाणौ सव्ये प्रियङ्गुमभितश्च महीवराौ। यदा एवं भगवान् गणेशः मध्ये परिकल्प्य तस्य अग्रे बिल्वम् अभितश्च रमा रमेशु। बिल्वमूले रमा रमेशः अर्थात लक्ष्मी नारायणाभ्यां तत्र स्थितिर्भवति। दक्षहस्ते बटजुषौ बटमूले दक्षिणभागे गिरिजा वृषाङ्कौ। गिरिजा और गिरिजाधवः। पृष्ठे पिप्पलजुषौ रतिपुष्प। अत्र पिप्पल क्वचित् माध्वीकवृक्षस्य तत्र वर्णनं वर्तते। ये पिप्पलं माध्विकम् एव पिप्पलवृक्षः भवति किम्? पिप्पलं पृथक् भवति। पिप्पलजुषौ रतिपुष्पबाणौ सव्ये प्रियङ्गुमभितश्च महीवराौ। प्रियङ्गु इति वृक्षविशेषः। ये बॉबी जी, अच्छा शिवम मणि जी, अच्छा क्वचित् बॉबी भट्ट जी। जी स्वामी चरण। प्रियङ्गु इत्यस्य
पर्यायः अन्विष्यते। पिप्पल इत्यस्य पिप्पलम् इत्यस्य पर्यायः, तदनन्तरं प्रियङ्गु इत्यस्य। स्वामिचरणाः कोऽपि अन्नविशेषः भवति प्रियङ्गोः। प्रियङ्गु कुदयी इत्यस्य पर्यायः। जी स्वामिचरणः। किन्तु तत्र कुदयी तु पादपः भवति, बहु तत्र औषधि विरुधा वृक्षः न भवति, तो तस्य मूले तो अत्र मन्ये प्रियङ्गु इति कश्चित् देशभाषानुरोधेन कस्यचित् अन्यस्य, अस्माभिः तु ये कस्य मूले वाराही इत्यस्य थुहर् इति देशभाषायां भवति, स्नुहि जी। स्नुहि तस्य वृक्षस्य मूले धरणीवराहौ समर्च्यते। तत्र स्वामिचरणाः तत्र शब्दकोशे कश्चित् अन्नविशेषः एवं लिखितं वर्तते मया दृष्टं। सो प्रियङ्गो तदेव स्वामिचरणः। प्रियङ्गो अपरः किम् आसीत्? पिप्पलः वा? पिप्पिलि, पिप्पलवृक्ष। तत्तु ज्ञातमेव। पिप्पलेव वा? जी। पिप्पल इति स्थाने गणपति स्वतन्त्रोपास्तो गणपति अर्चने तत्र भवति पिप्पली माध्वीकवृक्षाधस्ते, माध्वीकवृक्षाधस्थले भवति रतिरतिपतिभ्यां वसति। अच्छा जी। तद्दक्षिणे वटजुषौ गिरिजावृषाङ्गौ पृष्ठे पिप्पलजुषौ रतिपुष्पबाणौ। तो रतिः और रतिपतिः, तो रतिपतिः तु कामः अनङ्गः वर्तते, तस्य कश्चित् शरीरादिकं न भवति, अतैव पुष्पबाणः। स बाणः द्रावण मोहन शोषण इत्यादि पञ्चबाणयुतः, पञ्चबाणेषु एव तस्य अर्चना क्रियते रतेः रतिपतेः। सव्ये प्रियङ्गुः कश्चित् धान्यविशेषः, प्रियङ्गुः धान्यविशेषः। तो महीवराह प्रियङ्गुम् अभितश्च महीवराहो अस्माभिः धववृक्षस्य मूले लिपिमय पद में त्रिषड् इति त्रिकोणमध्ये प्रणवे गम् इति साध्यस्य अक्षरं लिखित्वा श्रीं ह्रीं क्लीं ग्लौं बीजे तत् संवेष्ट्य षट्कोणेषु बीजषट्कं तदनन्तरं अंगषटकम हृदयशिराशिखा कवचनेतरस्र अष्टदलेषु पदाष्टकं तद्बहिर्वृत्तत्रये मातृकाया पाशाङ्कुशारणां। मातृकां यद्वा आम ह्रीं क्रोम, पाशः भवति आम और पाश अंकुश क्रोम। मातृका अत्र बहिर्भूपुरद्वये आम ह्रीं इति लिखेत्। तो अंकुश इति उक्ते सति क्रोम अधिकं स्यात्, तो तत्र प्रमादवशात् यद्वा प्रस्थान तत्र कश्चित् अन्यां विधिम् अनुसृत्य एवं लिखितम्। ध्येया षट्कोणास्त्रिषु परितः पाशाङ्कुशा भयेष्टकराः सप्रमदा गणपतयो रक्ताकारा प्रभिन्नवद विवशाः। षट्कोणेषु ये सन्ति रिद्ध्यामोदादयः, रिद्ध्यामोद समृद्धि प्रमोद कान्ति समूह इत्यादयः, ते प्रमदा सप्रमदा गणपतयः रक्ताकाराः प्रभिन्नवद विवशाः। मदादिभिः ते अतीव मदोन्मत्ताः, किन्तु वरदाभयकारा, वरं ददानः
और वरदाभय पाशांकुश वरदाभयेष्टकराः सप्रमदा गणपतयो रक्ताकाराः प्रभिन्नवद विवशाः ध्येयाः। अग्रास्रावामोदः प्रमोद सुमुखैः सुमुखौ च तथाभिमतौ स्त्रियुगे अग्रे स्रावामोदः रिद्धि आमोदः अग्रे रिद्ध्यामोद समृद्धि प्रमोद रिद्ध्यामोद समृद्धि प्रमोद मदनावती दुर्मुख मदद्रवा अविघ्न द्राविणी विघ्निकर्त्री विसुधारा शंखनिधि वसुमती पद्मनिधि। विघ्न विघ्न करतारो विघ्न विघ्न मदद्रवा विघ्न और द्राविणी विघ्न कर्त्री। तो सभ्यावसभ्य भागे तस्य ध्येयो च शंख पद्म निधौ शंखनिधि पद्मनिधि वसुधारा शंखनिधि वसुमती पद्मनिधि एवं अष्ट प्रकृतयः सन्निधाः भगवता गणेशस्य परितः भवन्ति सप्रमदाः। रिद्धिः आमोदः समृद्धिः प्रमोदः कान्तिः सुमुखः। मौक्तिकमाणिक्यावौ वर्षन्तौ धारया धनानि सदा। मौक्तिक माणिक्य इत्यादीनां वृष्टिं कुर्वाणाः भवन्ति ये शंखनिधि पद्मनिधि इत्यादयः। सिद्धि समृद्धि चान्या कान्तिर्मदनावती मदद्रवया द्राविणी वसुधाराख्ये वसुमत्यपि विघ्ननिधि योगप्रमदाः। एवं विघ्नपतिं ध्यात्वा चत्वारिंशत्सहस्र एवं ध्यायन् चत्वारिंशत्सहस्रसंयुतं प्रजपेत लक्षचतुष्कम्। अस्य एक चतुः लक्षपरिमितं अस्य जपः भवति। चतुस्सहस्रं दीक्षितो मंत्री। अत्र दीक्षाया अनिवार्यता अपेक्षते। दीक्षां विना न सिद्ध्यति किमपि। तो दिनमनो सचत्वारिंशत् संख्यं संतर्पयेद् विघ्नं प्रतिदिनम् अनुदिनं दिनमनु तो चतुश्चत्वारिंशत् तर्पणं भवति। तदस्माभिः कदाचित् क्रियते गणेश माघ तत्र श्रावण भाद्रपदमासे। तो प्रतिदिनं तर्पणं कुर्यात्। उक्त जपान्ते मंत्री जुह्याच्च दशांशतो अष्टभिर्द्रव्यैः। जपं कुर्यात् जपानन्तरं तर्पणं कुर्यात् तर्पणानन्तरं मंत्री मौनेन मंत्री जुह्यात् च दशांशतो अष्टभिर्द्रव्यैः। अष्टद्रव्यैः तत्र अग्रे पृथुक मोदक पृथुक लाजा शक्तु इक्षु नारिकेल तिल कदली फल एभ्यः अष्टभिर्द्रव्यैः प्रतिदिनं होमादिकं कुर्यात्। यदि चतुर्लक्षपर्यन्तं जपः क्रियते चतुश्चत्वारिंशत्सहस्रं तर्पणं क्रियते तो चतुश्चत्वारिंशत् तर्पणं क्रियते तस्य दशांशः होमः क्रियते और तस्यापि दशांशः। तो अत्र एवम् अर्थक्रमः बलीयान् भवति यद्वा तत्र शिष्टक्रमम् अनुसृत्य सर्वान्ते तर्पणम्। चतुश्चत्वारिंशत् लक्षपरिमितं तस्य जपः तावत् सहस्रं भवति होमः तस्य दशांशं तर्पणम् और चतुश्चत्वारिंशत् वारं तर्पणम् और चतुर्वारं मार्जनम्। एवं अनुदिनमर्चितव्यो जपता मनमपि च मन्त्रिणा गणपः। प्रतिदिनं गणपः गणेशस्य मन्त्रं जपन् भगवतः गणेशस्य अर्चना विधेया। प्राक्प्रोक्त पद्मपीठे सशक्तिगे सासिकामनी विधिना सासिकामिनी सासिकामनौ विधिना असिकामतुरासन्न आसनमन्त्रः। असिकामनु आसनमन्त्रः। आसिका सासिका आसनेन सह आसिका मनोविधिना सशक्तिके सासिका मनोविधिना। तदनन्तरं तीव्रा ज्वालिनी नंदा सभोगदा कामरूपिणी पठ्यतां भविवडी जी स्वामी चरण। तेजोवरी तीव्रा ज्वालिनी नंदा सुभोगदा कामरूपिणी चोद्या तेजोवती च
तेजोवती च तत्या संप्रोक्ता विघ्ननाशिनी नवमी सर्वयुतं शक्तिपदं प्रोक्ता कमलासनाय नम इति च आसनमन्त्रः प्रोक्तो नवशक्त्यन्ते समर्चयेन्मुना आद्या मिथुनैरावृत्तिरपरा सनिधिभिरपि च षड्विघ्नैः अंगैरन्यमातृभिरपरेन्द्रा आद्यश्च पंचमी पूज्य। श्रवणम्। तदनन्तरं तीव्रा ज्वालिनी नंदा इत्यादीनां नवशक्तीनां सर्वयुतं शक्तिपदं प्रोक्ता कमलासनाय नमः। आपीठे यत्र भगवता गणेशस्य स्थापनं क्रियते तस्य चतुष्टिका चतुष्पादिका इत्यादीनां परतः तीव्रा ज्वालिनी नंदा भोगदा कामी कामरूपिणी उग्रा तेजोवती नित्या विघ्ननाशिनी एतासां शक्तीनां पूजनं क्रियते। तदनन्तरं कमलासनाय नमः अस्य भवति नाम आसनमन्त्रः। तो आद्या मिथुनैरावृत्तिरपरा सन्निधिभिरपि च षड्विघ्नैः। आद्यौ मिथुनैः, मिथुनः किं हृद्यामो सवद्दीप्ना मिथुनैः श्री श्रीपति गिरिजा गिरिजापति रधिरधिपति रधिरधिपति महीमहीपति। तो मिथुनैः आवृत्तिः प्रथमावृत्तिः, द्वितीयाः षड्विघ्नैः हृद्यामोदादिभिः षड्भिः। तदनन्तरं पञ्चमी तत्र अस्मिन्नेव वसुधारा शग्निनिधि वसुमती पद्मिनिधि इति अनयोरपि समावेशः जायते। अंगैरन्या मातृभिः अमरेन्द्राद्येष सप्पञ्चमी पूजा। मातृभिः ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही ऐन्द्री। तत्र चण्डिका इति चामुण्डा इति स्थाने चण्डिका वर्तते। गणपत्यर्चनपद्धत्यादौ चण्डिका इति पाठः स्वीकृतः। तदनन्तरम् इन्द्रादीनां दिक्पालानां आयुधादीनां वाहनादीनां च पूजनं क्रियते। दीक्षाभिषेकयुक्तः प्रजपेत् सम्पूजयेदिति गणेशम्। दीक्षा अभिषेकयुक्तः गुरोः सकाशात् दीक्षामवाप्य तदनन्तरं गुरुणा यदि दीक्षा अभिषेकः क्रियते, अभिषेकः नाम यावत् तस्य पुरश्चरणादिकं न भवति तावत् तस्तेन एवमेव मन्त्रसाधनादिकं करणीयम् इत्येव भवति प्रथमाभिषेकः। दीक्षाभिषेक संयुक्तः प्रजपेत् सम्पूजयेत् इति गणेशम्। अभिधीयते च पुनर्गुरुवादेशेन मंत्रिणो दीक्षा। तो अभिधीयते अस्य च गुरु आदेशेन मंत्रिणो दीक्षा। पुनः द्वितीयवारं विहित जपा यस्य पुरस्चरणं जातं तस्य द्वितीयाभिषेकः भवति। मध्ये च दिग्दलानां चतुष्टयाग्रे प्रविन्यसेत कलशान् दिग्दलान् दश दलपद्मं निर्माय यस्य चतुष्टय अग्रे कलशान् विनिक्षिपेत। क्षीरद्रू बिल्वरोहिणी पिप्पल फलिनी त्वगुद्भवैः क्वाथैः। क्षीरवृक्ष, बिल्व, रोहिणी, पिप्पल और फलिनी त्वग वृक्षेभ्य वृक्षाणां त्वगुद्भवे वृक्षाणां यत् बल्कलं भवति तस्तं जले निक्षिप्य क्वाथं निर्माय तेन घटान् पूरयेत्, कलशान् पूरयेत्। तस्मिन् गणपतिमिथुनानि आवाह्य उपचारैः अभ्यर्च्य हुत्वा होमादिकं विधाय पुनः तेन अभिषेकं कुर्यात् इति जपहुतार्चनाद्यै सिद्धौ मन्त्रेण कर्म कुर्वीत अष्टद्रव्यैवान्यैर्हुनेत तत्प्रयोजनावाप्त्यै। स्वरणाप्त्यै मधुना होमः अथ विहितपूर्णाभिषेकस्य विहितपुरश्चरणस्य नित्य कर्मसु निरतस्य एव काम्ये अधिकारः भवति। अतैव एवं विधः साधितमन्त्रः प्रत्यहं गणपत्यर्चनपरायणेन यदि कश्चित् कामनया कुर्यात् चेत् तत्तु स्वर्णप्राप्त्यर्थं मधुना हुनेत, गोसिद्ध्यर्थं पयसा गव्यपयसा, लक्ष्म्यर्थं लक्ष्मी प्राप्त्यर्थं सर्पिषा और शर्करया जो हो तो यशसा दधना यशकामी दधना जुह्वतु जुहुयात सर्वर्धये अन्नैः अन्नरस समृद्ध्यै तिलैः द्रव्याप्त्यर्थं
तण्डुलैः लाजाभिः पतये पतिकामी तण्डुलैः लाजाभिः पत्यर्थम अर्थात कन्यादिभिः यत्तस्य निमित्तं वा कस्याः निमित्तं मन्येन केनचित् होतु तत्र यजनादिकं कर्तुं शक्यते कुसुम्भकुसुमैः साश्वारीभिर्वाससैः वस्त्रादिकामनाया कुसुम्भकुसुमैः अश्वारी इति नामधेये पुष्पेण होमं कुर्यात् पद्मैर्भूपतिः यदि भूपतित्वम् इच्छति तर्हि पद्मपुष्पैः होमं कुर्यात् उत्पलैः नीलोत्पलैः श्वेतोत्पलैः वा नृपवधूं तन्मन्त्रिणः कैरवेः वशयेत् ये वशीकरणाय यदि राजवश्यार्थं पदमेन नृपवधू राज्ञां साम्राज्ञां वशीकरणाय उत्पलैः और कैरवेण मंत्रिभिः अश्वत्थादि समितिभिः यजमुखान अग्रजमुखान वर्णान वधूः पिष्टजैः वधूनां वशीकरणाय अग्रजमुखानां वशीकरणाय तत्तत् कामना भेदेन तत्तत् साध्य भेदेन एतेषाम् एभ्यः होमं कुर्यात् उत्तल्यादिभिरन्वहं च वशयेत् जुह्वन् अनावृष्टये यदि अनावृष्टिर्भवति कस्मिंश्चित् राष्ट्रे तो तत्र पुत्तलीं निर्वाय धान्यादि चूर्ण पिष्टेन पिष्टादिभिः तेन तेन होमं कुर्यात् तो ये पुत्तल्यादिभिरन्वहं च वशयेत् वशीकरणाय पुत्तल्याः होमं कुर्यात् अन्ना जुह्वन् अनावृष्टि इति अकाल इति नामधेयः तद्व्यावर्तनाय लवणेन और वृष्टि समृद्ध्यर्थं मंत्री वेतसैः वेतस नाम कश्चित् पुष्पविशेष वेत इति नामधेयः भवति तस्य पुष्पेण होमं कुर्यात् वेतसैः तस्य वेतसशकलैर्वा होमं कुर्यात् मन्त्रेणाथ पुरा मुनैव चतुरावृत्या समातर्प्य च श्रीशक्ति स्मरभू विनायक रतीर नामनैव बीजाति तो अनेन मंत्रेण पुरा अनेनैव मंत्रेण चतुरावृत्ति तर्पणं तर्पणादिकं विधाय शक्ति स्मर शक्ति श्री श्रीपति गिरिजापति रतिपति और मही महीपति और एतेष विनायक रतिः नाम्नैव बीजादिकं तत्रेषां बीजपूर्वकम् एतेषां चतुर्वारं तर्पणं कुर्यात् आमोदादि निधिद्वयं च सचतुः पूर्वं चतुर्वारकम् अर्थात् एकैकेन श्रियं तर्पयामि इति चतुर्वारं द्वितीयवारं श्रीपतिं तर्पयामि चतुर्वारं और तृतीयवारं मूलेन चतुर्वारं तर्पणं कृत्वा एक तर्पणं भवति एवम् आहत्य 44 वारं तर्पणं भवति आमोदादिनिधिद्वयं च सचतुः पूर्वं चतुर्वारकं मन्त्री तर्पण तत्परो विलसितं सम्प्राप्नुयात् मण्डलात् एकं मण्डलं 44 दिनानाम् एकं मण्डलं भवति यदि मन्त्री एवं प्रत्यहं तर्पणनिरतः स एकस्मिन् एव मण्डले 45 दिनाभ्यन्तरे स्वाभीष्टं प्राप्नोति एनं वक्ष्यमाणमन्त्रैरपि मूलेन देवाय चतुर्वारपूर्वकं तर्पयेत् इति भावः श्रीशक्तिस्मरभो विनायकरतीरिति श्रीबीजादिपूर्वचतुष्टय सम्बन्धा विनायकाः स्वामिनः रतयश्च ते तथोक्ता रमा रमेशादयः इत्यर्थः तत्र तान् नाम्नैव स्वस्वबीजादिकं चतुःपूर्वं चतुर्वारं तर्पयेत् तो तत्र बीजपूर्वकं तत्र सपर्यायाः सन्ति अस्माकं श्रीविद्यारत्नाकरे बीजपूर्वकं न भवति बीजानां पृथक् एव तर्पणं भवति श्रीं तर्पयामि ह्रीं तर्पये श्रीं तदनन्तरं रमारमेशं यद्वा श्रीं श्री
तर्पयामि ह्रीं महेश्वरौ तर्पयामि क्लीं रतिपुष्पबाणौ तर्पयामि गलौं महावराहौ तर्पयामि गिरिजाग्रे रतिरतिपति महिमहिपतिं तर्पयामि ततः ईशान भागे स्वबीज संबंधी मिथुन तर्पणम् इति सूचयितुं च विनायकरति ग्रहणम् तो कंग पुष्टि विनायकं तर्पयामि मंत्रांग बीज देवता तर्पणम् इति चतुःपूर्वकं कार्यं पुनरामोदादिकं निधिद्वयं चतुःपूर्वकं च मूलेन देवाय चतुर्वारं तर्पित एवं तर्पितं चतुर्विंशत्यधिकं शतं भवति चतुर्विंशति अधिकं शतं भवति अर्थात ये शताधिक चतुर्विंशति एवं अनया रीत्या भवति अस्माभिः तु श्रीविद्यारत्नाकर रीत्या एव तावत् तर्पणादिकं क्रियते चतुरावृत्ति तर्पणम् अनया रीत्या एव क्रियते तो पुरा शरीरेण अथ प्रकारान्तरेण तर्पणम् उच्यते तृतीय पर्यायः तर्पणस्य उच्यते देवस्य मूलमन्त्रेण इत्यतः तेन च दशधा विभज्य तर्पणीयम् तेन देवस्य दशवारं तस्य विभज्य मंत्रम् एव दशवारं विभज्य तेन तर्पणं क्रियते अथानन्तरं पुरा शरीरेण देवस्य शरीरसम्बन्धिभिः बीजापुरादिभिः इत्यर्थः तो दशवारं दशभुजा इत्यनुरोधेन दशवारं बीजापुरं तर्पयामि बीजगदां तर्पयामि इक्षु सारं इक्षु खण्डं तर्पयामि इक्षुकार्मुकं तर्पयामि रुजं पाशं तर्पयामि अंकुशं तर्पयामि चक्रं तर्पयामि गदेक्षु चाकारमूर्जा चक्रं बीजापूर्व गदेक्षु कारमूर्जा चक्रं धनुः तर्पयामि चक्रं धनुः बीजापूर्व गदेक्षु कारमूर्जा चक्राब्ज पाशोत्पलं पाशं तर्पयामि उत्पलं तर्पयामि पाशोत्पलं व्रीहग्रं तर्पयामि रत्नकलशं स्वविषाणं तर्पयामि व्रीहग्रं तर्पयामि रत्नकलशं तर्पयामि एवं शरीरेण देवस्य शरीरसम्बन्धिभिः बीजापुरादि रत्नकलशान्तरि मन्त्रैः एकादशभिः बीजापुरं तर्पयामि इत्याद्यैः तर्पयेत् इत्यर्थः तत्र एकविंशन्मन्त्राः आगताः असुनेति क्षिप्रमन्त्रे विघ्नादिदशानाम् अयुतेन मूलेन इत्यर्थः असुनेति पुनरस्मा सुचक्षु पुनः प्राणमि अमुना ये अमुना वर्तते असुना वा अमुना क्षिप्रमन्त्रे दश नामयुतेन मूलेन इत्यर्थः क्षिप्रप्रसादनाय गणपते ओम श्रीं ह्रीं क्लीं ग्रौं गं गणपते वरवरदां ह्रीं ग्रौं सर्वजनमे ब्रह्माणे क्षिप्रप्रसादनाय इति अत्र विशेषः भवति क्षिप्रमन्त्रेण विघ्नादिदशानाम् अयुतेन मूलेन इत्यर्थः गणपतये इत्यस्मात् पूर्वं तु योगः तत एकविंशन्मन्त्रः आगतः तृतीय पर्याये यत् तर्पणं भवति तत् दश आयुधानां तर्पणं भवति दश हस्तेषु यत्किमपि भगवतः गणेशेन विधृतं तेषां तर्पणं भवति तत् एकविंशति ततः अग्रे 39 मन्त्राः श्रीशक्ति स्मर भूविनायक विनायकरतीः नास्त्रैव बीजादिकम् इत्यष्टौ मन्त्राः कथिताः श्रीपति गिरिजागिरि रतिरतिपति महिमविति इत्यादि एतानाहत्य 39 अर्थात् 39 मन्त्राः भवन्ति तो आमोदादि निधिद्वयं च इति आहत्य 16 मन्त्राः 55 मन्त्राः सिद्धाः तैः चतुर्पूर्वं चतुर्वारं सन्तर्प्य मूलेन चतुर्वारं तर्पयेत् आरम्भकाल एव वा मूलेन चतुर्वारम् आरम्भे तु मूलेन चतुर्वारं तर्पयेत् तदनन्तरम् एकैकं कृत्वा केवलम् आयुधादीनाम् एतेषां 39 मन्त्राणाम् एकैकं कृत्वा तर्पणं कुर्यात् ततो अत्र वा तो वैकल्पिकेन एवं चतुर्थप्रकारः अपि अत्र आपतत् ततश्चतुश्चत्वारिंशदधिकं चतुश्शतं भवति ततो अवशिष्टानाम् आवरणानाम् एकैकवारं सन्तर्प्य पूजाशेषं समापयेत् इति तर्पणस्य
चत्वारि प्रकाराः अत्र प्रतिपादिताः। तो स्वगुरुक्रम एव अत्र शरणं भवति। स्वमनः कल्पितम् अपि कदाचित् एकां विधिम् अनुसृत्य तर्पणम् और कदाचित् अपरां विधिम् अनुसृत्य अपि तर्पणं न करणीयम्। स्वगुरोः सकाशात् गुरोः सका गुरुक्रमः नाम गुरुणा यथा तर्पणं प्रत्यहं कृतम् इदानीमपि वा यथा क्रियते तथा एव करणीयम्। और गुरुक्रमः गुरुणा च पुनः परमगुरुणा यथा कृतं तथैव गुरुणापि करणीयम्। एवं भवति त्रिपुरुषपरम्परातः अनवच्छिन्नपरम्परातः भगवतः तर्पणादिकम्। अन्यत्रापि सर्वत्र तन्त्रेषु मन्त्रयन्त्रानुष्ठानादौ त्रिपुरुषपरम्परातः यथा पतति यदा गच्छति तदैव अनुष्ठेयम्। पठ्यतां जी। अथ गजलिपि सूनुर् अथ गजलिभो नृपति नृपतिर्गजवन गजवन मध्ये प्रसादयेद्वारी तन्निकटे सुविशालं चतुरस्रं कारयेत् गृहवर्यम् परिवीतदृढावरणं तच्च चतुर्द्वारतोरणोल्लिखितं तस्मिन् मण्डपवर्गे चतुरस्रामुन्नतां स्थलीं कृत्वा। अथ गजलिप्सुः यदि गजकामी अर्थात हस्तिनां दीपानां मे प्राप्तिर्भवेदिति मनसि कामना स्यात् चेत् नृपतिः गजवनमध्ये यस्मिन् वने गजा अर्थात हस्तिनाः निवसन्ति तत्र द्वाराणां प्रसादनं कृत्वा चतुर्द्वारविशालं चतुरस्रं कारयित्वा तत्र गृहं निर्माय तस्य आवरणं दृढम् आवरणं निर्माय चतुर्द्वारतोरण इत्यादिभिः तं गृहम् अलङ्कृत्य तस्मिन् मण्डपवर्ये चतुरस्राम् उन्नतां स्थलीं चतुरस्रम् उन्नतां स्थलीं कृत्वा उत्तरभागे कुण्डं रचयेत् और तत्र चापज हरिभव मेषज चक्र प्रोक्तान् अथाक्षरान् मुद्री ऊर्ध्वादिमेखलासु क्रमेण चाप अज हरि भव मेषज ये एतेषाम् अक्षराणि किं सिंह ऊर्ध्वमेखलायां सिंहादि कर्कटान्तानि राश्यक्षराणि और मध्यमेखलायां मेषादि मीनान्तराणि अक्षराणि अधोमेखलायां लिखेत। तत्र ऊर्ध्वादिमेखलासु क्रमेण विलिखेत निजेष्ट समवाप्ये संप्रोक्तलक्षणयुतं प्रविचरयेत् मण्डलं स्थली मध्ये। संप्रोक्तलक्षणयुतं मण्डलं स्थली मध्ये विरचयेत् आवाह्य विघ्नेश्वरम् अर्चे विघ्नेश्वरम् आवाह्य अर्चनादिकं कृत्वा प्रागुक्ततन्त्रविधानकृत्या अत्र कृप्तिः तर्पणं तन्त्रविधानोक्त्या इति साधारण चतुश्चत्वारिंशत् चतुरावृत्तितर्पणं तत्र मन्त्राणां तर्पणं यद्वा गणेशस्य भगवतः प्रतिमायाः बीजापुर गदा इक्षुकारो इत्यादीनाम् एकैकं कृत्वा दशवारं तर्पणं कृत्वा यद्वा सर्वेषां चतुर्वारम् आदौ एव तर्पणं कृत्वा सर्वेषाम् एकैकवारं तर्पणं कृत्वा स्वर्गुरुक्रमानुसारी तर्पणादिकं विधाय निवेद्य चाथो सह भक्ष्यलीयै प्राज्येश साज्यैरपि भोज्यजातैः तदनन्तरं भगवते गणपाय आज्यं भक्ष्य चत्र भक्ष्यलीयैः चर्व्य भक्ष्य भोज्यलीह्य पेय इत्यादि प्राज्येश साज्यैरपि भोज्यजातैः आदाय वैश तदनन्तरं पूजनादिकं विधाय और नैवेद्यं समर्प्य वैश्वानरस्य अग्नेः आधानं तस्य कुण्डोपरि कुर्यात्। खण्डिलोपरि मन्त्रक्रमेः क्रमशः कृशानोः तैरैव पूर्वं जुहुयात् घृतेन तदनन्तरं घृतेन होमं कुर्यात् मन्त्रेण समृद्ध्या वा ततस्त्रिवारम्। तत्र तारेण लक्ष्म्यातिस्था स्मरक्ष्मा विघ्नेन क्रमशोऽनुवत्तैः तत्र एकवारं श्रीं ह्रीं क्लीं अनेन एकाहुतिः दीयते ग्लौङ्गं श्रीं ह्रीं क्लीं ग्लौङ्गं एकवारं तदनन्तरं श्रीं ग्लौङ्गं गणपतये एकवारं वरवरद द्वितीयवारं सर्वजनं मे भगवान् स्वाहा तृतीयवारम् एवं मन्त्रराजं विभज्य मन्त्री नवधा जुहोतु पुनः समस्तेन च मन्त्रवर्ण संख्यं प्रजुहन् अभिसर्पिषैव पूर्वप्रदिश्येत जुहुयात् वा
अधा अदृष्टद्रव्यै प्रसिक्तैर्मधुरत्रयेण पूर्वप्रदिष्टैः जुह्यात् अथवा अदृष्टद्रव्यै यदि किमपि कश्चित् विशिष्टतया किमपि न प्रोक्तं न उल्लिखितं तर्हि प्रसिक्तैर्मधुरत्रयेण एव प्रसिक्तैः समितिभिः जुह्यात्। अष्टद्रव्यैव अष्टद्रव्याणाम् उपरि एकवारं वर्णनम् आगतम्। अष्टद्रव्याः गणेशस्य अष्टद्रव्याः भवन्ति। अष्टद्रव्यैः मोदक, लड्डू पृथक, ये पृथक माने चिपिटा, चिवड़ा, लाजा, सक्तुः, इक्षुखण्डं, नारिकेलं, तिलाः, कदलीफलम् एतानि आहत्य अष्टद्रव्याणि भवन्ति। गणपत्यर्चने अष्टद्रव्याणाम् एव होमः क्रियते। संप्रोक्तलक्षणयुतं प्रविरजेदमण्डलं स्थलीमध्ये मध्ये एवं विधं मण्डलं निर्माय तत्र भगवन्तं विघ्नेश्वरम् आवाह्य अर्चनादिकं प्रोक्तं तन्त्रविधानकृत्या निवेद्य भक्षलेह इत्यादिकं समर्प्य तेनैव अष्टद्रव्यैः त्रिवारं पुनः अष्टद्रव्यैः प्रसिक्ते अष्टद्रव्ये मधुरत्रयेण प्रसिक्तैः अष्टद्रव्यैः अष्टद्रव्य मोदक लाजा पृथुक इत्यादि अष्टद्रव्यैः मधुरत्रयेण प्रसिक्तेन होमं कुर्यात्। स चतुश्चत्वारिंशत्सहस्रसङ्ख्यैः चतुश्शतैः चतुर्भिश्च दशैकचतुर्भिरपि हुताः चतुश्चत्वारिंशत् दिनैरतो हि चतुश्चत्वारिंशत् अस्य होमः चलति। तत्र दशकैः चतुर्भिः अर्थात् चतुश्चत्वारिंशत् दिवसपर्यन्तं होमः क्रियते। करिकलभाः ये किमर्थं भवति? राजभिः ये राजानः हस्तिकामिनः हस्तिम् इच्छन्ति अर्थात् ये बहवः हस्ति सैन्यं मे स्यात् इति कामनया एवं विधं होमं कुर्यात्। करिकलभाः करिभिः सम्पाद्यन्ते वटेऽत्र गणपतिना। गणपतिः अन्ते वटे करिकलभाः करिभिः सर्वापि करिण्यः अर्थात् हस्तिन्यः कलभानां सह तत्र प्राप्नुवन्ति। प्रतिदिनमवहार्य च विप्रान् संवर्धितस्तदाशीर्षि। अन्ते करिकलभा करणीभिः सम्पाद्यन्ते वटे अत्र गणपतिना सम्पूर्णं सम्पाद्य होमेन प्रतिदिनम् अभ्यवहार्य च विप्रान् संवर्धितः तदाशीर्षि। विप्राणां कृते हस्तिदानं कुर्यात्, गजदानं कुर्यात्। तेषां मातङ्गानां दद्यात् 50 दक्षिणां गुरवे यः एनं यज्ञं सम्पादयितुं कारयितुं समर्थः तेभ्यः 50 मातङ्गानां दक्षिणां दद्यात्। तो 50 मातङ्गाः भवन्ति। एकः हस्ति इदानीम् 1 कोटि अधिके प्राप्यते। 50 मातङ्गानां मूल्यं कति भविष्यति? 50 कोटि, 50 करोड़। तो तावत् आचार्यस्य दक्षिणा भवति। तद् विक्रीतं वसु वा प्रसादितायाथ तद्दशांशं वा। तो तद् विक्रीतं तावत् मूल्येन यदि 50 कोटि यदि 50 मातङ्गानां पालनादौ गुरूणां सामर्थ्यं न स्यात् तो तर्हि तावद् मूल्येन यावत् भूमिः क्रीयते तावत् धनं तावत् भूमिं दद्यात्। प्रसादितायाथ तद्दशांशं वा मिथुनानां गणपानां नित्योश्च मातृलोकेशानां मन्त्रैर्घृतेन हुत्वाभ्यर्च्य च होमं समाप्य सम्यक् मन्त्री। निधीनां मिथुनानां गणपानां
मिथुनानाम अर्थात रिद्ध्याम स्मृति प्रमोदादीनाम और निधीनाम वसुधारा शंखनिधि वसुमती पद्मनिधि जी उभयोः और अंग मात्रका अंगानाम हृदय शिरा शिखा कवच नेत्र अस्त्र और मातृकाणाम ब्राह्म्यादि मातृकाणाम लोकेशानाम इंद्रादीनाम मंत्र एक हृदयन हुत्वाभ्यर्च्य होमं समाप्य मंत्री सम्यक पुनरुद्धृत्य तदनन्तरं पुनः गणपतिम् आवाह्य और नैवेद्यादिकं समर्प्य सगणपतिं सावरणं अर्चनादिकं कृत्वा उद्वास्य हे स्वहृदये स्वहृदये विहरेद इत्यर्चनाक्रमो निर्दिष्टः। हृदयात् निर्गम्य पुर्यष्टकाकारं गणपतिम् अर्चनास्थण्डिलादौ समर्प्य तदनन्तरं ये एतावता ये 50 मातङ्गानां यत् दक्षिणा भवति तद्भवति राजभिः मतङ्गकामी गजादिकामिनः हस्तिकामिनः राज्ञा एवं विधः विजने गहने वने गत्वा एवं विधं यज्ञं विधाय तत्र दक्षिणा क्रियते। अनेन पुण्येन स राजा हस्तिभिः बहुवः हस्तिनः प्राप्यन्ते। एकस्मिन् अक्षौहिण्यां कति हस्तिनः भवन्ति? सन्ति कथा रामचन्द्रमहाभाग। आचार्य इदानीं न तत्र न वक्तुं पारये। अक्षौहिणी एकस्मिन् अक्षरे सहस्रशः भवन्ति गजा। अनेक कोटि मातंग गजाश्व रथपत्तिभिः सेविताम् अरुणाकारं ये संपत् सरस्वत्याः ध्याने एकस्मिन् सेनायाम् अनेक कोटि मातंग गजाश्व रथपत्तिभिः सेविताम् अरुणाकारां ध्यायेत् संपत् सरस्वती। संपत् सरस्वत्याः उपकृतः सतु राजा अतीव आढ्य सहस्रशः कोटिशः दिवान् प्राप्नोत्। तस्य कृते तेन प्रदेयं 50 कोटि रूप्यकाणि यद्वा 50 मातङ्गानां गुरवे तावत् आचार्याय तावत् परिमितं दक्षिणा दत्या। प्रोक्तस्तु एवं दशभुजमनोः संग्रहेणात्र भक्तो दीक्षां लब्ध्वा विधिवद बीजप्याथ हुत्वार्जयित्वा नुत्वा नीत्वा दिनमनुतथा तर्पयित्वा स्वकामान् लब्ध्वा चान्ति व्रजति मुनिभिः प्रार्थनीयं पदं तत्। विधिपूर्वकं गणेशस्य भगवतः आराधनां कृत्वा स मुनिभिः प्रार्थनीयं यत् परमं पदं वर्तते। सर्वानंद सर्वानर्थ निवृत्ति परमानंद प्राप्ति रूपम परमं पदम तम प्राप्त। स्मृति पीठ पिनाकी सानुग्रहो बिंदु संयुक्तः बीजमेतद् भुव प्रोक्तं संस्तंभनकरं परं चतुरीयो विलोमेन तारादिबिंदु संयुतः वैग्नो मंत्रो रदन्तोर्चा विधो मे पीठान्तकः। गणकस्य द्वितीयः मन्त्रः अस्य उद्धारः अत्र अस्मिन् दीयते। अस्य श्वः भविष्यति अस्य स्वाध्यायः। अच्छा जी, किञ्चित् ऋजुविमर्शिनी अर्थरत्नावली इत्यस्य स्वाध्यायः क्रियते। देवीं कुलकलोल्लास प्रोल्लसन्तीं परां शिवां। तत्र प्रोल्लसन्तीम् इत्यस्य महाशक्तिपुञ्जात्मना जगद्वपुषा प्रोल्लसन्तीम् इत्यर्थः। संविदेव भगवती स्वन्तस्थितं जगद् बहिः प्रकाशयति दर्शनरहस्यम् इति दर्शनरहस्य। अक्षोटम ये प्रसेवकादिव अक्षोटम। तथा प्रसेवके पूर्वमेव विद्यमानम् अक्षोटफलम् अखरोटफलं वर्तते। तं निष्कार्य कश्चित्
तत्र प्रगडीकरोति तद्वदेव स्व अन्तःस्थितं जगत् बहिःप्रकाशयति। अद्य वर्गानुक्रमयोगेन यस्यां मात्राष्टकं स्थितं वन्देतामष्टवर्गोत्तमः सिद्ध्यष्टकेश्वरीं। वर्गानुक्रमयोगः वर्गाणां यः अनुक्रमः आकाचाटा तप यश इति क्रमेण यस्यां मात्राष्टकं स्थितं यस्यां यस्य अभ्यन्तरे, तो तत्र मात्राष्टकम अष्टमात्रा यस्य अभ्यन्तरे स्थितं ताम अष्टवर्गोत्तम महासिद्ध्यष्टकेश्वरी, मतलब मात्रा भी भगवत्या अभ्यन्तरे स्थितः और अष्टवर्गेभ्यः या समुत्थिता। एवं अन्योन्यजन्यजनकत्वात् वाग् शाब्दी सृष्टि ही शब्दसृष्टेः जन्यजनकत्वं वर्तते। मात्राष्टकं स्थितं सर्वमन्त्रसारभूतसामान्योक्तं ब्रह्माद्याष्टकं स्थितम्। अधिष्ठात्रितया वर्गाधिष्ठात्र्यो ब्रह्माद्याः प्राणिनः संसारयन्ति। श्रीतिमरोद्घाटतन्त्रे करन्धचितिमध्यस्था ब्रह्मपाशावलम्बिका पीठेश्वर्यो महाघोरा मोहयन्ति मुहुर्मुहुः। करन्ध्र ब्रह्मरन्ध्र तस्य मध्ये करन्धचितिमध्यस्था ब्रह्मपाशावलम्बिका ब्रह्मपाशम् आलम्ब्य पीठेश्वर्याः, तत्र पीठेश्वर्याः पीठानां ये कामपूर्ण जकारान्त इत्यादि पीठानां यद्वा अकारादि अगजटादि पीठानां अष्टवर्गानाम् अधिष्ठात्रीणां पीठानां तत्र पीठेश्वर्याः महाघोरा मोहयन्ति मुहुर्मुहुः। वर्णा अष्टमहावर्गाधिष्ठात्रेण स्थितं महाविभूति अणिमादि सिद्ध्यष्टक स्वामिनि इत्यर्थः। तत्र विद्याशरीरसत्ता मंत्ररहस्यम् इति शिवसूत्रम् अत्र उदाहृतं। सर्वमन्त्रहृदयभूतं महारहस्याख्यं विश्वाभेदमया अहं विमर्शरूपं वीर्यं सूचितं तदत्र स्पष्टं न भवति इति सूत्रार्थस्तदुक्तवृत्त्या लिख्यते। विद्या पराद्वयपद प्रधा शरीरं स्वरूपं यस्य सविद्या शरीरो भगवान शब्दराशिः तस्य या सत्ता अविशेष विश्वाभेदमय पूर्णाहं विवर्षात्मा स्वरत्वा सा मंत्राणां रहस्यम् उपनिषद तंत्र सद्भावे सर्वे वर्णात्मका मंत्रा तीर्थशक्तात्मका प्रिये शक्तिस्तु मातृका गेया सा जज्ञेया शिवात्मिका। अयम अर्थो अतिरहस्योपि वितत्य स्फुटीकृतः तथा च न जानन्ति गुरुं देवं शास्त्रोक्तान् समयास्तदा दम्भकौटिल्यनिरता लौल्यान्धाः क्रियया उच्यता अस्मात्तु कारणात् देवी मया वीर्यं प्रवोकितम्। तो तत्र शेषास्तु तेन गुप्तेन ते गुप्ता तेन गुप्तेन ते मंत्रा और शेषा वर्णास्तु केवलम्। तो वर्णान् मंत्रा भी वर्णात्मका भवन्ति, किन्तु यावत् दम्भ कौटिल्य गुरु शास्त्र प्रमुखान् समयाचार विमुखान् दम्भ कौटिल्यादिषु निरताः विषयेन्द्रिय विषयलौल्यं तेन अंधीकृताः क्रिया उच्छिताः यत् प्रातः मध्याह्न सायं इति कृत्ये ये प्रमत्ताः सन्ति तेषां कृते मंत्रलाभः न स्यात् इति कृत्वा भगवता परमेश्वरेण ते गुप्ताः। तो गुप्ता मंत्रा यावत् निष्कीलं या येषां कीलनं न भवति तावत् ते सर्वे तावत् ते गोपिता एव और तावत् ते वर्णा एव तावत् केवलं वर्णाः तेषां सारथघोषादिवत् समुद्रघोषादिवत् तेषाम् अर्थ एव न। तो अत एव प्रोक्तम् इति पीठिका निबन्धनं कृत्वा सा तु मातृका देवी परतेजसमन्विता यया व्याप्तमिदं विश्वं स ब्रह्म भुवनात्मकम्। अतएव यस्यां मात्राष्टकं स्थितम् यस्यां मात्राष्टकं वर्गानुक्रमयोगेन यस्यां मात्राष्टकं स्थितं वन्देताम् अष्टवर्गोत्तमः सिद्ध्यष्टकेश्वरी। तत्र मन्ये इत्यपि अर्थस्य सम्यक् लगति यत् मात्राष्टकं यत्र स्थितम् अर्थात् मयूराण्डरसन्न्यायेन मातृकाष्टकं यस्मिन् पश्यन्ती दशायां स्थितं तत्र वामा ज्येष्ठा इति दशायां यस्मिन् मात्राष्टकं स्थितं
वंदेताम अष्टवर्गोत्था और संहार दशायाम अष्टवर्गोत्थितम अष्टवर्गेण उत्थिताम वंदेताम अष्टवर्गोत्थ महासिद्ध्यष्टकेश्वरी अष्टवर्गोत्थ महासिद्ध्यष्टकम या अष्टकरूपिणी या ईश्वरी भवति तत् अघजटादिवर्णानां तत् पश्यन्त्यादिषु पश्यन्त्याः पराया च परमेश्वरेण अभिनाभूता एवं या अष्टवर्गोत्थ अष्टवर्गेभ्यः या समुत्थिता और अष्टवर्गेषु या स्थिता अर्थात यस्यां मात्राष्टकं स्थितम् और या च अष्टवर्गेभ्यः समुद्भूता ताम सिद्ध्यष्टकेश्वरीं वन्दे इत्यप्यस्य स्थितिकृत्यम् और सृष्टि सृष्टिषोन्वेक्ष दशाम् अवलंब्य एवं विधोप्यर्थः सम्यक् सुसंगतः सम्यक् लगते विद्या शरीर सत्ता मंत्र रहस्यम विद्या शरीरम मंत्रमयी या भगवत्या मंत्रात्मकं विग्रहं भवति विद्यात्मकं तदैव मंत्र रहस्यम भवति तन्मन्त्रं परमेश्वरेण गोपितं ये गुरुणा यस्य निष्कीलनादिकं विधाय सम्यक् पाठादिकं कुर्वन्ति निष्कीलनं यद्वा मंत्रान् संस्कृत्य व्यवहरन्ति तेषां कृते मंत्रा भवन्ति और ये एवं न कुर्वन्ति तेषां कृते केवलं वर्णा एव दैनन्दिन प्रयोगे यथा ये हालिका नापिता पांसुलपादाः ये वाचं प्रयुञ्जन्ति अर्थानभिज्ञाः वाचं प्रयुञ्जन्ति तद्वदेव सर्वेषां तत् सर्वेभ्यः मंत्राः जायन्ते विद्या शरीर सत्ता मंत्र रहस्यम इत्यत्र वन्देताम् अष्टवर्गोत्तमा सिद्धिष्टकेश्वरीम् और प्रथमः किमासीत् वर्गानुक्रम योगेन यस्यां मात्राष्टकं स्थितम् इत्यस्य ये महत् निगूढोऽभिप्रायः अस्ति टीकायाम् इदानीम् अस्माभिः रत्नावली अधीयते श्वः अपरा पीठिकाम् अध्येष्यामः ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभासि नारायण सुई अष्टमी श्वः भविष्यति नम्यन्ते पामित्राणि श्वः वर्तते जी स्वामी बुधवासरे